अस्माकमत्र उप इत्येतत् पर्यन्तम् आगतमासीत् खलु। उप इत्युपजनम् इति। अनु इति सादृश्यापरभावम् अपि इति संसर्गम् उप इत्युपजनम्। उपजनः नाम सामीप्यम् इत्यर्थः। अयं शब्दः आधिक्यार्थे अस्ति इत्यपि दुर्गाचार्यव्याख्याने अस्ति। उपजन शब्दस्य सामीप्यार्थे प्रयोगः, कदाचित् जननार्थे प्रयोगः, कदाचित् वृद्ध्यर्थे प्रयोगः, आधिक्यार्थे अस्ति इति दुर्गाचार्येण अत्र वस्तुतः उक्तमस्ति। उपजायते नाम आधिक्यं भवति, वृद्धिर्भवति इत्यर्थः। एवमपि श्रुतौ भवितुमर्हति, यतोहि श्रुतिमेव मुख्यतया अनुलक्ष्य अयं ग्रन्थः विरचितः अस्ति। लोके तु तादृशार्थः तथा न दृश्यते। उप इत्युपजनं सामीप्यम्, अत्र हिंदी अर्थेपि सामीप्यार्थे एव प्रदत्तः अस्ति। इतः परमस्ति परि इति सर्वतोभावम्। परि इत्युपसर्गः सर्वतोभावं वदति। सर्वतोभावः एवम् अस्माभिः प्रयुज्यते। परिभ्रमति, पर्यटति, सर्वत्र भ्रमति इत्यर्थः। परिभ्रमति, परिव्रजति, पारिव्राज्यं, परिव्राजकः एवम् उच्यते खलु। परिव्राजकः सर्वत्र भ्रमति इति कारणादेव सः परिव्राजकः, एकत्र न तिष्ठति। परिव्राजकः इति परिशब्दः सर्वतः, सरौण्ड इति अर्थं दर्शयति इति वदति। परि इति सर्वतोभावम्, पर्यायः इत्यादि एवमेव भवति। परितः इत्येव अस्माभिः उच्यते। परितः। अधि इति उपरि भावम्। अधि इत्युपसर्गः उपरि भावम् आचष्टे। उपरि भावः ऊर्ध्वदेशः इति अर्थं दर्शयति। तथा अधिशेते, अधितिष्ठति, अध्यारोहणम्। तत्र अधि इत्युपसर्गः ऊर्ध्वदेशमेव अभिधत्ते। अधि इत्युपरि भावम् तदेव अधिकरणम् इत्येव भवति खलु। अधिकरणम् उपरि भावः एव तत्र अस्ति। अधि इति उपरि भावम् अन्यमपि अर्थम् अयं बोधयति इति दर्शयति। ऐश्वर्यं वा, ऐश्वर्यं वा। ऐश्वर्यं नाम अत्र ईश्वरभावः, ईश्वरत्वम्। ईश्वरत्वम् ऐश्वर्यम्, ऐश्वर्यं वा आचष्टे अयम्। एवं लोके प्रयोगः अस्ति। अधीश्वरः, अधिपतिः, अधिकारी, अधिष्ठाता, अधिनायकः। अधि इति ईश्वरभावं दर्शयति। ईश्वरः स्वामी, स्वामित्वं दर्शयति। क्रियापदेन साकम् अधि इत्यस्य स्वामिपरकार्थे अधि तथा न दृश्यते, किन्तु उपरि भावः यः अस्ति तेन ईश्वरभावः अपि वक्तुं शक्यः अस्ति। ईश्वरभावः अपि तत्र स्थितो भवति। यथा हरिः वैकुण्ठम् अधिशेते अथवा आदिशेषम् अधिशेते, तदुपरि तिष्ठति स्वामित्वेन एव।
एवं अधि इति ऐश्वर्यं वा आचष्टे इति वदति। एवं उच्चावच वचान अर्थान प्राहुः, एवं अनेक प्रकारान अर्थान प्राहुः उपसर्गाः, अतः एव ते अर्थवन्तः, तेषाम् अर्थः अस्ति इति वदति। अन्ततः तत्र दुर्गाचार्यः एवं दर्शयति अत्र आख्यातस्य हृण्यहरणे इत्यादीनां भूसत्तायाम् इत्यादीनां यः अर्थः अस्ति हृण्यहरणे इति, अयं सामान्यः अर्थः, अर्थात धातुः अर्थसामान्यं वदति, अर्थसामान्यं वदति। उपसर्गः उपसर्गः अर्थ विशेषं वदति, विशेषं वदति इति दुर्गाचार्यः अन्ते उक्तवान्। तर्हि आख्यातस्य अर्थ विक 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 करणम् आचष्टे इत्यस्ति खलु तत्र पूर्वं, तत्र एवम् उक्तवान्, नामाख्यातयोः अर्थ विक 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 विकरणं प्राहुः, नाम्नः आख्यातस्य च अर्थ विक्रियाम् आहुः। विकरणं विकारः, विकारः विशेषः, तम आहुः। तर्हि अर्थसामान्यं यदस्ति, अर्थसामान्यम् आख्यातस्य मूल अर्थः, अर्थविशेषः प्रादीनाम् अर्थः इति अत्र निश्चयः प्रदत्तः अस्ति निरुक्तशास्त्रे। किन्तु पूर्वपक्षः आसीत् हृण्यहरणे इति धातौ एव अनेके अर्थाः, अनेकार्थत्वं भवति धातूनाम्, अनेके अर्थाः सन्ति, किन्तु पूर्वं सामान्याकारक अर्थः निर्दिष्टो भवति, हरणार्थः। उपसर्गस्य योगः यदा जायते अन्यस्य वि प्र सम इत्यादीनां योगः यदा जायते तदा तदा भिन्नः अर्थः तत्र प्रदर्शितो भवति। एवं पूर्वपक्षः आसीत्, तथा न भवति, एवं वक्तव्यम् इति वदति। अर्थसामान्यं प्रतिपादयति शुद्धमाख्यातं यदा उपसर्गयोगः जायते तदा विशिष्टः अर्थः तत्र प्रतीयते। स च अर्थः प्रादीनामेव भवति, आख्यातस्य न भवति इति स्पष्टम् उक्तवान्। तस्मात् निरुक्तशास्त्रस्य अयम् अभिप्रायः। अर्थान् प्राहुः, अनेकप्रकारकान् अर्थान् प्राहुः वदन्ति, ते उपेक्षितव्याः। उपेक्षितव्याः नाम नेग्लिजिबल इति न अर्थः। विलक्षणार्थः अत्र अस्ति उप इति सामीप्यार्थे। उपेक्षितव्याः नाम सम्यक् सामीप्येन सम्यक् अवलोकनीयाः इत्यर्थः। दूरात् अवलोक्य यत्किञ्चित् तत्र अस्ति इति निग्लेक्ट् न करणीयं, सम्यक् अवलोक्य तत् किम् इति द्रष्टव्यम्। उपेक्षितव्याः सम्यक् अवलोकनीयाः। समीपतः यथा अर्थबोधः सुष्ठुः स्यात् तथा ते द्रष्टव्याः इत्यर्थः। ईक्षितव्याः, द्रष्टव्याः, उपेक्षितव्याः। उपेक्षा इति शब्दः अस्माकम् अस्मिन् काले उपेक्षा तुच्छतार्थे प्रयुज्यते। औदासीन्यम्, उपेक्षाभावः, तथा अत्र नास्ति। इतः परं वदति,
इतः परमस्ति अथ निपाताः। प्रकरणं भिन्नमिदानीम् आरब्धं स्पष्टतया दृश्यते अथ शब्दस्य उच्चारात्। अथ निपाताः। निपाताः अन्तिमतया स्थितानि पदानि। चतुर्थमेतत् पदं निपातः तेषां निरूपणं करोति। वचेषु अर्थेषु निपतन्ति। अनेकेषु अर्थेषु अनेकप्रकारकेषु अर्थेषु निपतन्ति इति निपाताः। निपातशब्दस्य अयमर्थः। अनेकेषु प्रकारेषु एते निपतन्ति। निपतन्ति नाम तिष्ठन्ति इत्यर्थः। तेषु अर्थेषु तिष्ठन्ति इति कारणात् ते निपाताः उच्यन्ते। निपाताः। अयमपि उपमार्थे न अप्युपमार्थे अपि कर्मोपसंग्रहार्थे अपि पदपूरणाः। उपमार्थे अपि ते निपतन्ति। केचित् कर्मोपसंग्रहार्थे केचित् पदपूरणाः भवन्ति इति तेषां विभागत्रयं दर्शयति। निपाताः प्रधानतया त्रिषु अर्थेषु एव निपतन्ति। एकः अर्थः उपमार्थः, अपरः अर्थः कर्मोपसंग्रहः, अन्यः अर्थः पादपूरणं पदपूरणम्। इति त्रिधा विभागः प्रदर्शितः अस्ति। केचित् उपमार्थे केचित् अथवा कदाचित् केचित् कदाचित्। यतोहि एकः अनेकेषु अर्थेषु तिष्ठति। कदाचित् उपमार्थे कदाचित् कुत्सितार्थे अन्येषु अर्थेषु सः भवति। कर्मोपसंग्रह नाम कर्मणः संयोगः अर्थसंबन्धः, अन्यस्य अर्थस्य संबन्धः कर्मोपसंग्रहः। उपमा इत्यस्य तु अर्थः ज्ञायते सादृश्यम् इत्येव अर्थः। उपमा सादृश्यं। पदपूरणाः अपि ते सन्ति। पदं पूरयितव्यम् अर्थः येषान्ते पदपूरणाः इत्युक्तवान् दुर्गाचार्यः। पदं पूरयितव्यम् अर्थः येषान्ते पदपूरणाः। अर्थात् ऋङ्मन्त्रेषु अक्षराणां नियमो भवति। अक्षरसङ्ख्यायाः नियमः अस्ति। गद्यात्मकेषु मन्त्रेषु अक्षरसङ्ख्यायाः नियतिर्नास्ति, किन्तु स्तुत्यात्मकेषु ऋङ्मन्त्रेषु अक्षरसङ्ख्यायाः नियतिः अस्ति। तदा तत्र मात्रापूरणार्थं वर्णस्य आवश्यकता भवति। तदा तु हि च इत्यादीनां तत्र स्थापनं भवति। तदा उच्यते ते पदपूरणाः अपि भवन्ति। पादपूरणार्थे प्रयुक्ताः इत्यर्थः। चवयितु हि इति श्लोक एव लोके उच्यते। एवमुच्यते, मम नाम रामकृष्णः चवयितु हि इति। सदा पाठं करिष्यामि चवयितु हि इति श्लोक एव समाप्यते। पादद्वये चवयितु हि तस्य कः अर्थः चेत् पादपूर्णार्थे प्रयुक्तानाम् अर्थः नास्ति। एवं हास्यमुच्यते। पदपूरणाः अपि निपाताः भवन्ति इति वदति।
तदपि अनेकधा कल्पनीयं भवति। एक एव कश्चित् निपातः अनेकेषु अर्थेषु तिष्ठति, वचेषु अर्थेषु निपतति। अपि च कश्चित् केवलं पदपूर्णार्थे अथवा कश्चित् केवलं कर्मोपसंग्रहार्थे एव तिष्ठति, एवमपि अत्र दृश्यते। तत् वयम् इदानीम् अवलोकयामः। तावदेव अनेकप्रकारेषु अर्थेषु निपतन्ति तिष्ठन्ति इति कारणादेव निपाताः इत्युच्यन्ते। व्याकरणशास्त्रे निपात्यते खलु यत्किञ्चित् पदं। निपात्यते नाम प्रकृतिप्रत्ययादि योगबलं विना एव तस्मिन् अर्थे तत् स्थाप्यते। गवर्नमेंट द्वारा अथवा अन्यत्र अन्यत्र एवं भवति खलु, डिग्री नास्ति चेदपि, योग्यता नास्ति चेदपि अस्य कृते तत् स्थानं दीयते। भवतु कश्चित् क्रीडालुः भवति चेत् महान् जनः, तस्य सर्टिफिकेट् नास्ति चेदपि यत्किञ्चित् नास्ति चेदपि यत्किञ्चित् पोस्ट् दीयते अन्ते, निपात्यते सः पोस्ट् मध्ये। ईदृश अर्थे सामान्यतः निपातः इति कल्पना अस्माकम् अस्ति। निपात्यते, तत् साक्षात् डैरेक्ट् एतदेवं भवतु इति निश्चयः क्रियते, किन्तु अत्र न तथा, भिन्नः एव अर्थः। अनेकेषु अर्थेषु ते तिष्ठन्ति इति कारणात् निपाताः इति उक्तवान्। निपातस्य प्रायः अव्ययम् इति व्यवहारः सामान्येन क्रियते अस्माभिः। प्रायः तथा व्यवहारः लोके भवति। अव्ययं यद् भवति तदेव प्रायः अत्र गृह्यते। तेषाम् एते चत्वारः उपमार्थे भवन्ति। तेषां मध्ये एते चत्वारः, एते के इति अग्रिमवाक्ये वदिष्यति। एते चत्वारः निपाताः उपमार्थे भवन्ति इति वदति। उपमार्थे चत्वारः सन्ति। ते के इति चेत् इदानीं वर्णयिष्यति। प्रथमः अस्ति इव। इव इति भाषायाञ्च अन्वध्यायञ्च। इव इति निपातः सादृश्यार्थे अस्ति भाषायाम्, अपि च अन्वध्यायम्। अन्वध्यायम् नाम वेदे छन्दसि इत्यर्थः। सप्तम्यर्थकम् इदं पदम् अन्वध्यायम्। अध्यायः नाम वेदः। अन्वध्यायम् अनुदिनम् इत्यादि अस्ति खलु, दिने दिने अनुदिनम्, अध्याये अध्याये अन्वध्यायम्, दिने दिने अनुदिनम्, अध्याये अध्याये अन्वध्यायम्, अन्वध्यायञ्च। अध्याय शब्दस्य अर्थः वेदः। तस्मात् सामान्य एव अर्थः अत्र अस्ति। अध्याये अध्याये इत्यादि कल्पना तु न क्रियते। अन्वध्यायम् नाम छन्दसि इत्यर्थः। साधारण एव अर्थः। भाषायां नाम लौकिकभाषायां। लौकिकभाषायां नाम अस्मिन् काले अस्माभिः व्यावहारिकसंस्कृतम् इति यदुच्यते तत्र। भाषा इति पूर्वकाले व्यवहारः आसीत्। भाष्यते अस्माभिः, मन्त्रः न भाष्यते, तस्मात् मन्त्रः दैवी वाक्। किन्तु लोके भाष्यते या सा भाषा व्यावहारिकसंस्कृतम् इति वयम् इदानीं व्यवहरामः। न संस्कृतम् आसीत्, किन्तु मन्त्रेण भाषणं न क्रियते खलु। तस्मात् भाषायाम् इति भाषा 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 भाषायां छन्दसि पृथक् पृथक् एव अस्ति। अष्टाध्यायी ग्रन्थेषु पृथक् एव तद् दृश्यते। छन्दसि भाषायाम् इति पृथक् प्रयोगः। भाषा नाम का इति चेत् भाषाशब्देन सामान्याकारार्थः न ग्राह्यः, संस्कृतभाषा एव, किन्तु व्यावहारिकी।
इव इति भाषायाञ्च अन्वध्यायञ्च। तर्हि अत्र उदाहरणं किम् इति चेत् एकम् उदाहरणं प्रदर्शयति अग्निरिव, इन्द्रः इव, अग्निरिव मन्यो तुषितः सहस्व इति मन्त्रवाक्यम् उच्यते। मन्युदेवताकः सः मन्त्रः इति अस्ति। अग्निरिव मन्यो तुषितः सहस्व, हे मन्यो मन्युदेव अग्निः इव तुषितः नाम ज्वलितः, सहस्व शत्रून् नाशय इत्यर्थः। सहस्व नाम शत्रून् नाशय इति अर्थः तत्र उच्यते। एवमयं मन्त्रः, अग्निः इव ज्वलितः त्वं शत्रून् नाशय। अग्निरिव इति केवलम् उदाहरणमात्रं प्रदत्तमस्ति। अग्निरिव तत्र अन्यः मन्त्रः अस्ति, इन्द्र इव इति यदस्ति तत्रापि कश्चित् मन्त्रः अस्ति, सम्यक् न स्मर्यते। एवं वाक्यं सामान्यतया इत्थमस्ति, इन्द्र इव ध्रुवः, इन्द्र इव ध्रुवः, इन्द्र इव ध्रुवः मन्त्रः ज्ञायते वा? इन्द्र इव ध्रुवः राष्ट्रं धारय इति आगच्छति अन्ते। तदेव इन्द्र इव इति मन्त्रः प्रदत्तः। तत् इन्द्रः इव, इन्द्रः यथा तथा इत्येव अर्थः। अग्निः इव, अग्निः यथा तथा, तुषितः ज्वलितः एवम् उदाहरणं प्रदत्तम्। तर्हि इव इत्यस्य सादृश्यार्थे प्रयोगः मन्त्रेषु दृश्यते इति दर्शयति। एतत्तु लोकेपि प्रसिद्धमस्ति इति कारणेन तथा किमपि अत्र विशिष्टं किमपि नास्ति। इव इत्यस्य सादृश्यार्थे एव प्रयोगः सामान्यतया अस्ति। चत्वारः इत्युक्तवान्, प्रथमं प्रदर्शितवान्, इदानीं द्वितीयं दर्शयति न इति कश्चित् निपातः। न इति प्रतिषेधार्थियो भाषायां। न इति यः अस्ति निपातः सः प्रतिषेधार्थकः अस्ति भाषायां। प्रतिषेधं करोति, सत्यं। न गच्छति, न करोति, न पठति। निषेधार्थे अस्य प्रयोगः दृश्यते भाषायाम्। उभयम् अन्वध्यायम्, किन्तु वेदे अन्वध्यायं छन्दसि उभयं द्वयमपि भवति। द्वयं नाम किम् इति चेत् निषेधार्थः अपि च उपमार्थः, सादृश्यार्थः इत्येतद् द्वयमप्यस्ति छन्दसि। एतदस्माभिः पूर्वं न ज्ञायते स्म। न इत्यस्य सादृश्यार्थे अपि प्रयोगः मन्त्रे अस्ति इति न ज्ञायते स्म। इदानीम् एषः दर्शयति। निषेधार्थस्तु अस्ति एव, सादृश्यार्थोऽपि अस्ति इति दर्शयति। अन्वध्यायं छन्दसि द्वयमपि भवति। उदाहरणेन सह स्पष्टीकरोति नेन्द्रं देवममं सत। नेन्द्रं देवममं सत। अत्र प्रकरणं सम्यक् न उद्धृतवान्। अयं जनः इन्द्रं देवत्वेन न गणयति। न इन्द्रं देवम् अमं सत। इन्द्रं देवत्वेन न मन्यते स्म इत्यर्थः। हिंदी अर्थः प्रदत्तः अस्ति वा पृथक्? निषेधार्थ एव प्रयोगः, किंतु वेद में दोनों ही निषेध वहाँ है। और इंद्रदेव को नहीं माना। पश्यत, नेन्द्रम देवममं सता। एवं मंत्रः अयम्। अत्र
निषेधार्थे प्रयोगः अस्ति इति प्रतिषेधार्थी यः। सत्यं लोके तु एतत् प्रसिद्ध्या ज्ञायते एव अस्माभिः, न एवम् इत्यादि प्रयोगः क्रियते। इदानीम् अस्य एतत् बहु सम्यक् दर्शयति। न इत्यस्य निषेधार्थकत्वं कुत्र, सादृश्यार्थकत्वं कुत्र इति दर्शयति। तद् बहु सम्यक् अस्ति। पुरस्तादुपचारः तस्य यत् प्रतिषेधति, यत् प्रतिषेधति तस्य पुरस्तादुपचारः अस्ति चेत् निषेधार्थः अस्ति इति द्रष्टव्यम्। यस्य प्रतिषेधं कर्तुं वक्ता इच्छति तस्य पुरस्तात् नाम पूर्वम् आदौ उपचारः तस्य उच्चारः क्रियते चेत् निषेधार्थः अस्ति इत्यर्थः। संस्कृते एषा एव शैली अस्ति वस्तुतः। लौकिकसंस्कृते इत्थमेव अस्माकं शैली अस्ति। नञः पूर्वं प्रयोगः, निषेधः यस्य क्रियते तस्य पूर्वं प्रयोगः। देशभाषासु कदाचित् अन्तेपि प्रयोगः भवति नञः, किन्तु पूर्वं प्रयोगः अत्र भवति। संस्कृते तथैव। तत् पुरस्तादुपचारः, तस्य पुरस्तादुपचारः यत् प्रतिषेधति, यत् सः निषेधति तस्य पुरस्तात् पूर्वम् उपचारः उच्चारः क्रियते। तर्हि गमनं निषेद्धुमिच्छति चेत् न गच्छति इति, गच्छति न इति न वक्तव्यम्। लौकिकसंस्कृते इत्थमेव अस्ति। नकारः कदाचित् दूरे अस्ति चेदपि अन्वयकाले तं पुरस्तादानीय एव वयम् अन्वयं साधयामः। न करोति, नाकरोत्, अकरोत् न इति उच्चारं न कुर्मः। देशभाषायाम् एवं न भवति, अन्तेपि नञ् भवितुम् अर्हति, भवति प्रायः। नञ् अन्ते भवति खलु, वङ्गभाषायां प्रायः एवमेव भवति खलु, अन्ते अस्ति काबोना एवम् अन्ते एव आगच्छति। अन्ते भवति। किन्तु अत्र न तथा। हिंदी भाषायाम् आदौ अस्ति। आदौ अस्ति। प्रसंगान्तरे किं भवति हिंदी भाषायां प्रसंगान्तरे किं भवति, होता ही नहीं है। तत्र अन्ते आगच्छति खलु, नञ् अन्ते आगच्छति। होता ही नहीं है। संस्कृते अपि ते किं कुर्वन्ति, प्रमादं कुर्वन्ति। अत्र हिंदी अभ्यासकारणात् किं कुर्वन्ति, प्रमादः जायते। तदा भवत्येव नहि इति उच्चारं कुर्वन्ति। भवत्येव नहि, संस्कृते एवं न वक्तव्यं। न भवत्येव अथवा नैव भवति, नैव इत्येव आधिक्येन दृश्यते। नैव भवति इति वक्तव्ये भवत्येव नहि, होता ही नहीं है, तस्य साक्षात् अनुवादः अस्ति सः। संस्कृतशैली एवं नास्ति। निषेधस्य पुरस्तादुच्चारः, यस्य प्रतिषेधं कर्तुम् इच्छामः तस्य पुरस्तादुच्चारः क्रियते। अपरमेकमिदानीं वाक्यं प्रदर्शयति। दुर्मदासो न सुरायाम् हृत्सु पितासो दुर्मदासो न सुरायाम् इति पूर्णं वाक्यमेतत्। पीतासः नाम पीताः। पीताः के इति चेत् सोमरसाः। यज्ञकाले पीताः सोमरसाः युद्धं कुर्वन्ति इत्युच्यते। युध्यन्ति। हृत्सु पीतासो
युध्यन्ति दुर्मदासो नसुरायाम्। दुर्मदासः नाम मदयुक्ताः, उन्मत्ताः, उन्मादयुक्ताः, मद्यपानं कृत्वा यथा परस्परं युध्यन्ति तद्वत् अन्तः गत्वा सोमरसाः अपि युद्धं कुर्वन्ति इति अत्र मन्त्रे वर्ण्यते। पानानन्तरम् अन्तः गत्वा युद्धं कुर्वन्ति। युद्धं कुर्वन्ति नाम तं किञ्चित् भ्रामयन्ति, किञ्चित् उन्मादः जायते, तदा यत्किञ्चित् दृश्यते चेत् अहो आश्चर्यम् इत्यादि भाषणम् आरभन्ते, सामान्यमेव दृष्ट्वा। कञ्चित् जनम् आह्वयति, एय్ आगच्छ इति उच्चारयति, युद्धम् आरभ्यते अन्तः। सुरा नाम दारु इत्यप्यर्थः, सुरा नाम सोमरसः इत्यपि अर्थः अस्ति। सुरायां पीतायां यथा उन्मादः जायते तद्वत् सोमपानेऽपि उन्मादः जायते इत्युच्यते। सोमपानं तु मया तु न कृतमस्ति, कृतवन्तः अपि तथा उन्मादः जायते इति तु न उक्तवन्तः। भवितुमर्हति, किञ्चित् उन्मादकत्वं किञ्चित् तत्र सामर्थ्यं भवितुमर्हति। आल्कोहाल् इत्युच्यते, तादृशस्य कस्यचित् अंशस्य तत्र एवं स्यात्। दुर्मदासः इव, सुरायां पीतायां दुर्मदासः न, दुर्मदासः इव इत्यर्थः। दुर्मदासः न उन्मत्ताः इव। पीतासः सोमाः, पीताः सोमाः, सोमरसाः युध्यन्ति अन्तः। एवमयं मन्त्रः। न इति परमुच्चारः अस्ति। एवं मृगो न भीमः कुचरो गिरिष्ठाः इत्यस्ति खलु। मृगो न भीमः, मृगः इव भयङ्करः। मृगो न भीमः, मृगः न भीमः इति न अन्वयः। मृगः भयङ्करः नास्ति इति न अर्थः। मृगः इव अयं भयङ्करः। त्रिविक्रमः, तत्र विष्णोः वर्णना अस्ति। तत्र त्रिविक्रमस्य विष्णोः वर्णना क्रियते मन्त्रे। भाष्यम् अवलोकयन्तु ज्ञायते तत्र। मृगो न भीमः कुचरो गिरिष्ठाः यस्योरुषु त्रिषु विक्रमणेषु अधिक्षयन्ति भुवनानि विश्वा। यस्य उरुक्रमणेषु महत्सु पदेषु अधिक्षयन्ति भुवनानि विश्वा। सर्वाणि भुवनानि अन्तर्भवन्ति इति वदति। मृगो न भीमः, इदानीमस्य अर्थं दर्शयामः। दुर्मदासो न सुरायाम् इत्युपमार्थीयः। उपरिष्टादुपचारः तस्य येन उपमिमीते। तर्हि येन साकं प्रकृतम् अर्थम् उपमिमीते तुलयति। प्रकृतम् अर्थं येन साकम् उपमिमीते तुलयति, तुलनां करोति। यथा काव्येषु मुखम् इति पदार्थः प्रकृतः, तं चन्द्रेण साकम् उपमिमीते तुलयति, तदा मुखं चन्द्रः इव इति उच्यते। तद्वदत्रापि प्रकृतम् अर्थं येन सार्धम् उपमिमीते तस्य पुरस्तात् न तस्य उपरिष्टात्, पश्चात् इत्यर्थः। परं पश्चात् उपचारः क्रियते, अस्य उच्चारः क्रियते। तर्हि अत्र किम् अस्ति? सोमरसाः ये सन्ति, सोमाः, सोमरसाः अत्र
प्रकृताः सन्ति, पीताः सोमरसाः प्रकृताः, ते कीदृशाः इति चेत् ते दुर्मदासः इव इति वक्तव्यम्, इव इत्यत्र न इत्युक्तम् परम्। इव इत्यर्थे न इत्यस्य उच्चारः। तस्मात् निरुक्तकारः अत्र किञ्चित् बुद्ध्या सम्यक् प्रयुक्तवान्, नञ् इति उच्चारं न कृतवान्। न नञ् इत्युच्चारः नास्ति। नञ् इत्युच्यते साक्षात् तत् निषेधार्थे एव तिष्ठति, तथा न मन्तव्यं, न इत्येव स्वीकृतवान् अस्ति। तर्हि अत्र उन्मत्तैः साकं सोमरसरसानां तुलना क्रियमाणा अस्ति इति कारणात् सोमरसरसानां यैः साकं सादृश्यम् इष्यते तद्वाचक पदात् परम् उपरिष्टात् पश्चात् न इत्यस्य उच्चारः क्रियते। स्पष्टमस्ति। उपरिष्टादुपचारस्तस्य येन उपमिमीते। तर्हि पूर्वं भवति चेत् निषेधार्थे, परं भवति चेत् उपमार्थे। इतः परं वदति चिदित्येषः अनेककर्मा। चित् चित् इति लौकिकसंस्कृतेऽप्यस्ति कश्चित् इत्यादिषु। तत्र चित् चनप् इति प्रत्ययः परिकल्पितः अस्ति, किन्तु तादृश आकृतिः दृश्यते। कश्चित्, कश्चन। अत्र चित् चित् नाम अत्र चितिशक्तिर्नास्ति। चित् इति चेत् चित्, चिदौ, चिदः इति शब्दः अस्ति। चिन्मय इति इत्यादि चित् अस्ति, तत् चित् अत्र नास्ति पदं। चित् इति अत्र निपातः कश्चित्। चित् इत्येषः अनेककर्मा। अनेककर्मा शब्दस्य का अर्थः? अनेकानि कर्माणि यस्य सः। कर्मशब्दस्य अर्थः इत्यर्थः ह्यः अस्माभिः दृष्टं। कर्मशब्दस्य अर्थः इत्यर्थः। तर्हि चिदित्येषः अनेकार्थकः इत्यर्थः। चिदित्येषः अनेककर्मा, चिदित्येषः निपातः अनेकार्थकः अस्ति। उदाहरणेन एकैकमर्थं दर्शयति। उदाहरणं किम् इति चेत् आचार्यश्चिदिदं ब्रूयात् इति पूजायाम्। तर्हि पूजार्थे अपि चित् इत्यस्य प्रयोगः अस्ति इति दर्शयति। इदानीं पूजार्थे आचार्यश्चिदिदं ब्रूयात्। तर्हि अत्र कीदृशः भावः अस्ति इति चेत् आचार्यः एव इत्थं वक्तुं पारयेत्, तस्माद् अन्यः न। आचार्यश्चिदिदं ब्रूयात् इति पूजितार्थे तदा चित् इत्यस्य अर्थः भवति। आचार्य एव वक्तुं पारयति, न अन्यः इति भावं ज्ञापयितुम् आचार्यश्चिदिदं ब्रूयात्। पूजायां नाम गौरवार्थे। सम्माननं, गौरवम्, आदरः इत्यर्थः पूजा शब्दस्य। आराधनादि अर्थः पूर्वं कैश्चित् छात्रैः लिखितं। पूजायां नाम आराधनं, लोके क्रियते खलु आरति इत्यादि। तथा अर्थः कल्पितः, तथा अर्थः अत्र नास्ति। पूजा नाम गौरवम्, आदरः इत्यर्थः। कन्फ्यूषन् भवति तत्। यथा धातुः अस्ति यजपूजायाम् इति। पूजार्थे तत्र भिन्नः अर्थः अस्ति, गौरवमात्रं नास्ति तत्र। इदानीं किं करोति? मध्ये मध्ये प्रसंगेण प्राप्तं शब्दं सः निर्वक्ति, तस्य निरुक्तिं प्रदर्शयति। प्रसंगतः प्राप्तं कञ्चित् कञ्चित् शब्दं स्वीकृत्य तस्य अर्थं प्रदर्शयति। यथा अत्र आचार्यः इति शब्दः प्राप्तः, अयम् अत्यन्तं श्रेष्ठः शब्दः शास्त्रे श्रूयते। आचार्यः इति। आचार्यवान् पुरुषो वेद इत्यपि अस्ति खलु।
आचार्य शब्दस्य कः अर्थः? आचार्यः इत्यत्र अर्थः आचारं ग्राहयति। शब्दशास्त्रबलेन किं प्रतीयते? चर गतिभक्षणयोः इत्यस्मात् आङ् इत्युपसर्गपूर्वकात् ण्यत्प्रत्यये कृते सति आचार्य इति शब्दः सामान्यतया प्रतीतिर्भवति। तावता एव अस्य शब्दस्य पूर्णाभिप्रायः प्रतीतो न भवति। पूर्णाभिप्रायं व्याख्यातुम् अन्यदन्यद् बलम् आवश्यकं। तत् बलमेव शास्त्रबलं श्रुतिबलं। तत् बलेन अयमर्थः ग्राह्यः इति इदानीं दर्शयति। आचारं ग्राहयति इति सः आचार्यः। आचारं ग्राहयति। ग्राहयति नाम ग्रहणं कारयति। आचार शब्दस्य अर्थः प्रायः ज्ञायते भवद्भिः। सदाचारः शिष्टाचारः इति अस्माभिरुच्यते। वेदशास्त्र शिष्टादिभिः प्रणीत जीवन कार्यकलापः। आचारः आचारं ग्राहयति इति आचार्यः अयम्। तर्हि आचारं ग्राहयति इत्यत्र इतोपि सूक्ष्माभिप्राय कोऽप्यस्ति वा अस्ति? आचिनोति अर्थान् आचिनोति बुद्धिमिति वा? शास्त्रार्थान् आचिनोति संगृह्णाति अथवा वर्धयति अथवा बुद्धिं वा आचिनोति। आचिनोति इत्यस्य अन्यः अर्थः परीक्षा इत्यपि अर्थः व्याख्याने प्रदत्तः अस्ति। बुद्धिम् आचिनोति, बुद्धिं परीक्षते। बुद्धिसामर्थ्यं छात्रस्य बुद्धिसामर्थ्यं यः परीक्षते अस्य इत्थं सामर्थ्यमस्ति इति सः एव तत् परीक्ष्य ज्ञातुमर्हति। तस्मात् सः आचार्यः। बुद्धिम् आचिनोति। आचिनोति इति आचार्यः। आचिनोति किम् इति चेत् शास्त्रार्थान् आचिनोति नाम संगृह्णाति, सम्पादयति। कश्चित् श्लोकः अस्ति खलु, प्राचीनश्लोकः अस्ति खलु, आचिनोति च शास्त्रार्थान् आचारे स्थापयत्यपि स्वयमाचरते चैव तस्मात् चाचार्य उच्यते। आचार्य उच्यते। एष एव अर्थः तत्र अस्ति। आचारं ग्राहयति यत् पूर्वमुक्तं तदेव साक्षात् तत्र अस्ति। आचारं ग्राहयति। सः आचार्यः। आचिनोति अर्थान् आचिनोति बुद्धिमिति। तत्र पूर्णः अर्थः सम्यक् उक्तः। आचिनोति च शास्त्रार्थान् आचारे स्थापयत्यपि, अर्थात् सः अन्यानपि आचारयति। आचारं ते यथा कुर्वन्ति तथा सः प्रेरयति, चालयति। एवं चालयति। स्वयं तूष्णीं तिष्ठति किम् इति चेत् न, स्वयम् आचरते चैव। स्वयं सः तत् करोति, अनुतिष्ठति। तद् बलादेव सः आचारयति। आचरणं स्वयं नास्ति, सर्वं व्यर्थं भवति। स्वयं तद् ज्ञानम् आवश्यकं। स्वयम् आचारः नास्ति चेत् तस्य सामर्थ्यं न भवति। अतः श्रीकृष्णेन तत्र यद् उक्तमासीत् तत्र उपदेक्षन्ति ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः इत्यत्र तत्त्वदर्शिना उक्तम् एव तत् फलवत् भवति। अतत्त्वदर्शिना उक्तं फलवन् न भवति इत्युक्तमस्ति। आचार्यः नाम तादृश एव यः स्वयं करोति। मिनिमम् स्वयम् आचरणं स्यात्। उपदेशमात्रेण किमपि न फलति। गीताग्रन्थः यः अस्ति सः कृष्णस्य स्वजीवनमासीत्। जीवने कृष्णः तत् कृतवान् आसीत्। तस्मात् सः बोधयति। बोधितं कार्यक्षमं भवति। अतत्त्वदर्शिना बोधितं कार्यक्षमं न भवति। एवं वक्तारस्तु सहस्रशः लभ्यन्ते, कर्तारः न लभ्यन्ते। कर्ता एव प्रशस्यते शास्त्रे। अतः आचिनोति अर्थान् आचिनोति बुद्धिमिति वा।
तर्हि चित् तर्हि आचार्य इत्यत्र पूज्यार्थः कस्मात् कारणादागतः इति चेत् सः एवं करोति, शास्त्रार्थान् ग्राहयति, जीवनोपदेशं ग्राहयति, तस्मादयं एषः पूज्यः अस्ति, अतः तादृशः एवं वक्तुं पारयेत् इत्यादि स्थले चित् आचार्यश्चिदिदं ब्रूयात्, कालिदासश्चिदिदं कुर्यात् इति कालिदासस्य महात्म्यं दृष्ट्वा ईदृशं कार्यं किमपि कर्तुं पारयति चेत् सः कालिदासः कुर्यात् इति कालिदासश्चिदिदं कुर्यात् वदेत्। ततः परं दधिचित् इत्युपमार्थे इत्युक्तवान्। उपमार्थे चित् इत्यस्य प्रयोगः अस्ति। कथम् इति चेत् दधिचित् दधिचित् ओदनः इति दुर्गवृत्तौ अस्ति। दधिचित् ओदनः, ओदनः दधिचित् दधिवत् अस्ति। ओदनं दूरात् अवलोकयामश्चेत् दधिवत् दृश्यते खलु। दधिचित् ओदनः उपमार्थे। ओदनस्य बहु प्रशंसा अस्ति। ओदनस्य उल्लेखः पुनः पुनः क्रियते शास्त्रग्रन्थेषु, तस्य बहु महत्त्वमस्ति। ओदनमुद्ब्रुवते परमेष्ठी वा एषः इति मन्त्रः अस्ति खलु। यदोदनः तस्य भिन्नमेव। महापुरुषाः अपि तेन साकं भिन्नतया व्यवहरन्ति स्म। यथा श्रीरामकृष्णः, श्रीरामकृष्णस्य जीवनमवलोकयन्तु। श्रीरामकृष्णः येन केनचित् प्रदत्तं फलं यत्किञ्चित् सः गृह्णाति स्म, किन्तु ओदनं न गृह्णाति। ओदनं ग्रहणीयं चेत् तत् स्वपत्न्या वा केनचित् विशिष्टेनैव क्रियते चेत् गृह्णाति, येन केनचित् प्रदत्तं न गृह्णाति। ग्रहणमेव न करोति। फलादिकं भुङ्क्ते इति नार्थः। येन केनचित् प्रदत्तं फलं भुङ्क्ते इत्यपि मया न उक्तं। तत् अस्तु इति रिसीव् करोति। ओदनं दीयते चेत् रिसीव् न करोति। तस्य भिन्न एव व्यवहारः अस्ति। विषयः स भिन्नः। दधिचित् ओदनः, दधिवत् अस्ति ओदनः इति। तर्हि अत्र सादृश्यार्थे चित् इत्यस्य प्रयोगः दृश्यते। कुल्माषांश्चिदाहर इत्यवकुत्सिते। अवकुत्सितार्थेपि गर्हितार्थेपि चित् इत्यस्य प्रयोगः। गर्हितार्थः अवकुत्सितार्थः। वाक्यं किमस्ति? कुल्माषांश्चिदाहरः। एतद् लोके अस्माभिः प्रयुज्यते। भवान् पशुपालनं करोतु, गोपालनं करोतु इति। अर्थात् अन्यद् युक्तं कार्यं कर्तुं भवान् न योग्यः। ईदृश अर्थे कञ्चित् जनं किमपि फलमानयतु इति कश्चित् जनः प्रेषितवान्। पिता वा गुरुर्वा ज्येष्ठः वा कश्चित् जनः कञ्चित् दूतं प्रेषितवान्, तत्र गत्वा तत् करोतु। सः कर्तुं न पारितः। एवं प्रत्यहम् अवलोकयति। यत्किञ्चित् कार्यम् उच्यते चेत् सः तत् कार्यं कर्तुं न पारयति। जलम् आनयति चेत् सम्यक् आनेतुं न पारयति। सम्यक् कृत्वा तत् कर्तुं न पारयति। फलम् आनयति चेत् यत्किञ्चित् फलम् आनयति। युक्तं फलं दृष्ट्वा सम्यक् अस्ति वा नास्ति वा इत्यवलोक्य नानयति। यत्किञ्चित् कर्तुं न पारयति। भवान् किमानेतुं पारयति? कुल्माषान् आहर इति कश्चित् तर्जितवान्। कुल्माषशब्दस्य कः अर्थः? कुलेषु सीदन्ति इति कुल्माषाः। यत् धान्यं कुलेषु एव सीदति। धान्यं पूर्वकाले किमासीत्? पूर्वकाले यत्र कुत्र धान्यागारः क्रियते स्म गृहे एव, तत्र दीर्घकालं यावत् धान्यं तिष्ठति चेत् तत् नष्टं भवति। अस्मिन् काले तु केमिकल् स्थाप्यते इति कारणेन नष्टं न भवति। पूर्वकाले एवं व्यवस्था नासीत्। पूर्वकाले तस्य शैत्यम् अथवा आर्द्रता यथा न स्यात् तथा रक्षणं कुर्वन्ति स्म। तावता यावत्पर्यन्तं तद् धान्यं तिष्ठति तावत्पर्यन्तं तिष्ठेत्, परं न तिष्ठति। ततः परं तत्र
अंकुरं भवति, दुर्गन्धः जायते, वर्णस्य परिवर्तनं जायते, एतद् भवति खलु लोके धान्यं दीर्घकालं यावत् तिष्ठति चेत्। ततः परं तद् भोक्तुं न शक्यते, तावदेव नास्ति, तत् वप्तुमपि न शक्यते क्षेत्रे। कृषिकार्यार्थमपि उपयुक्तुं युक्तं न भवति। तर्हि तत् व्यर्थं धान्यं कुलेषु नाम गृहेषु सीदन्ति नाम नश्यन्ति, नष्टाः भवन्ति इति कुल्माषाः। अन्यः अपि अर्थः अत्र दुर्गाचार्येण दर्शितः। कुलेषु नाम धान्यसमूहेषु सीदन्ति, सीदन्ति नाम नष्टानि भवन्ति, नष्टाः भवन्ति। अर्थात उत्तम धान्यम् आनीय स्थापयामश्चेत् भिन्नं भिन्नं धान्यं, तत्र यत् नष्टं धान्यमस्ति तत् धान्यसमूहे एव तुच्छमिति इदानीं गण्यते अस्माभिः। एतद् धान्यमिदानीं गर्हितं भवति, गर्हितस्य धान्यस्य कुल्माषः इति नाम। कुलेषु धान्यसमूहेषु तत् गर्हितम्। एवमपि अर्थः पूर्वम् उक्तः अर्थः प्रसिद्धः एव अस्ति। कुलं नाम गृहं। कुलशब्दः वंशार्थे यथा प्रयुज्यते तथा गृहार्थेपि प्रयुज्यते खलु कुलं। गुरुकुलम् इत्यत्र बहु स्पष्टमेव तदस्ति। कुलेषु सीदन्ति नश्यन्ति इति कुल्माषाः। कुले नाशस्य कारणं दीर्घकालं यावत् अवस्थानमेव। अस्मिन् काले तु लोके यत् धान्यं दीयते सर्वकारद्वारा अन्यान्यमाध्यमेन तद् धान्यं दीयते, तद् दीर्घकालिकं धान्यं केमिकल् द्वारा रक्षितं भवति। एतत् सम्यक् नास्ति। तस्मात् पूर्विकाणां तथा आहारशुद्धिर्नास्ति चेदपि आरोग्यसम्पत्तिः महती आसीत्। इदानीं यत् केमिकल् मिक्सिङ्ग् अस्ति तेन कारणेन तत् धान्यस्य सामर्थ्यं प्रनष्टं, शरीरमपि केमिकलैस्ड् जातमस्ति। पूर्वकाले एवं नासीत्। धान्यं प्रनष्टं चेत् त्यजन्ति स्म, किन्तु यावत् धान्यम् अस्ति तत् परिशुद्धमासीत्। परिशुद्धं धान्यम् इदानीं किञ्चित् विरलं भवति, यतो हि धान्योत्पत्तिकाले एव केमिकल् स्थापयन्ति उत्पत्तिकाले। तत्रापि तत् फुल् गोबी इत्यादिकं भवति खलु मार्केट् मध्ये, तत् अवश्यं न भोक्तव्यं। कश्चित् मत्परिचितः अस्ति, सः फुल् गोबी एव प्रायः 5 राज्येषु प्रसारयति, तावत् वर्धयति सः क्षेत्रे। सः साक्षात् कथयति त्वया तत् न भोक्तव्यमिति। इति सः साक्षात् माम् उक्तवान्। न योग्यं तत्। किमर्थमिति चेत् तत्र यत् फुल् भवति तस्य इंजेक्ट क्रियते केमिकल, इंजेक्शन कृत्वा ततः परम ऐसा फुल जाता है। तस्मात् तत् ब्रेन कृते सर्वं कृत्वा गैस करोति, पूर्वम् औष्ण्यं करोति। दर्शने तु न ज्ञायते, सर्वमेव एवं कुर्वन्ति। अतः सम्प्रति यद् धान्यम् अस्ति प्रायः कुल्माषधान्यमेव सर्वं, कुल्माषांश्चिदाहार। यत्किञ्चिदपि कार्यं सम्पादयितुं योग्यः यः नास्ति तं प्रति गुरुः वा पिता वा ज्येष्ठो वा अन्ते कोपेन तुच्छबुद्ध्या उक्तवान् कुल्माषांश्चिदाहार, मूर्ख इति तर्जितवान्। कुल्माषांश्चिदाहार तत्र चित् इत्यस्य अवकुत्सितार्थे प्रयोगः अस्ति इति दर्शयति। कुल्माषाः कुलेषु सीदन्ति। अस्तु, परं पश्यामः।